येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। कियत् पर्यन्तं वयम् आगतवन्तः? भवतष्ठक्षसौ तत्सूत्रं करणीयं खलु? एवं तत्पूर्वसूत्रं वा नामधेयस्य वृद्धसंज्ञा वक्तव्या इति वार्तिकं वयं दृष्टवन्तः। रैट् रैट्। एकनिमेषः। भवतः ठक्छसौ इति सूत्रं। भवतः ठक्छसौ। यदा ठक्छसौ इति किञ्चित् इतोपि प्रकरणम् अग्रे अनुवर्तेत। एकनिमेषः। कियदस्ति सूत्रसंख्या 13। भवतः ठक्छसौ इति द्विपदं सूत्रम्। भवतः ठक्छसौ इति द्विपदं सूत्रम्। रैट्। भवतः तत्र वृद्धात् इति अनुवर्तते पूर्वसूत्रात्। वृद्धात् इति अनुवर्तते। वृद्धात् इति अनुवृत्तिः शेषे तद्धिताः ज्ञाप्रातिपदिकात् अन्य सर्वमस्ति प्रत्ययाः परश्च। एतत् सर्वं तत्र अधिकारः भवति। भवतः इति शब्दः, भवत् शब्दः अस्ति। भवत् शब्दः तत्र त्यदादिगणे भवत् शब्दः अस्ति। त्यदादिगणे भवत् शब्दः अस्ति। तेन कारणेन तत्र किं भवति? तस्य वृद्धसंज्ञा अस्ति। वृद्धात् भवतः एतौ स्तः इति। वृद्धात् वृद्धसंज्ञकात् इत्यर्थः। वयं ह्यः पठितवन्तः। वृद्धिर्यस्य अचामादेः तद्वृद्धम् इति वृद्धसंज्ञाविधायकम् एकं सूत्रम्। त्यदादीनि च इति वृद्धसंज्ञाविधायकम् अपरं सूत्रम्। त्यदादीनि च इति सूत्रेण त्यदादिगणे पठितशब्देभ्यः सर्वेभ्यः शब्देभ्यः सर्वादीनि सर्वनामानि इति सूत्रं पश्यतु। तत्र पार्श्वे भवति त्यदादीनि इति। तत्र ते अपि वस्तुतः सर्वनाम संज्ञकानि भवन्ति। तत्र त्यदादीनामः इति सूत्रमपि अस्ति। त्यदादीनामः इति सूत्रमपि अस्ति। तत्र भवन्तः सर्वनाम पश्यतु। अचन्त पुल्लिङ्गप्रकरणे सर्वादीनि सर्वनामानि इत्यत्र एषः गणः प्रदत्तः अस्ति। भवन्तः द्रष्टुं शक्नोति। पठनीयमस्ति। त्यद् तद् एतद् इत्यादि। तत्र भवत् इति शब्दः अपि अस्ति। भवत् इति शब्दः अपि तत्र अस्ति। तर्हि वृद्धसंज्ञकात् भवत् शब्दात् किं भवति? तत्र भवत् शब्दात् किं भवति? तत्र त्यदादिगणे अत्रापि वस्तुतः शब्दद्वयमस्ति। भवत् भूधातोः शत्रुप्रत्ययान्तः भवत् अपि अस्ति। भू शत्रु, तत्र भू अत् इति भवति। तत्र पुनः तत्र किं भवति? भू अत् इति भवति चेत् तत्र सार्वधातुकगुणः भवति। तर्हि तत्र भू अत् इति भवत् इति शब्दः अपि उत्पद्यते।
सः भवत् शब्दः कुत्र नास्ति, सः भवत् शब्दः त्यदादिगणे न भवति, स भिन्नः अस्ति। तेन कारणेन आचार्यः अत्र एतदुक्तवान् वृद्धात् भवत इति। अत्र किमस्ति इत्युक्ते भूधातु नास्ति, अत्र भाधातु अस्ति। अत्र भाधातोः किं भवति, डवतु प्रत्ययः भवति। भाधातोः डवतु प्रत्ययान्तः शब्दः अस्ति भवत्। भाधातोः डवतु प्रत्ययान्ते अपि भवत् भवति, भूधातोः शत्रुप्रत्यये अपि भवत् भवति। तर्हि त्यदादिगणे यः भवत् अस्ति तद् वस्तुतः भाधातोः डवत् प्रत्ययान्तशब्दः अस्ति, डवतु प्रत्ययान्तः शब्दः अस्ति, तदा अवगन्तव्यं तत्। तेन कारणेन बुद्ध्या आचार्यः वृद्धाद् भवत इति उक्तम्। अन्यथा उभयत्रापि भवति। अन्यथा भवत् इति शब्दद्वयं द्वयोः शब्दयोः अपि वृद्धसंज्ञा भवति। तत्र द्वयोः शब्दयोः वृद्धसंज्ञा नास्ति। वृद्धसंज्ञा केवलं वृद्धसंज्ञकभवत् शब्दः इत्युक्ते एकमेव अस्ति, तद् भाधातोः डवतु प्रत्ययान्तः शब्दः। तत्र अन्यः शब्दः भिन्नं भवति। तत्र पश्यतु, वयं सर्वदा लिखामः यदा सन्देशेषु भवदीयः इति। तर्हि भवदीयः इति कथं शब्दः निष्पन्नः, तत्र भाधातोः डवतु प्रत्ययान्तः भवत् शब्दः। तस्मात् तत्र अत्र भवति, यदा भवदीयः छ प्रत्ययः भवति, छस् प्रत्ययः भवति, ई आदेशः भवति, भवदीयः इति रूपं भवति। तर्हि वृद्धाद् भवतः एतौ स्तः। एतौ इत्युक्ते कौ, ठक् प्रत्ययः अपि भवति, अन्यथा छस् प्रत्ययः अपि भवति। तत्र मनोरमायां तत्र मनोरमां किञ्चित् पश्यामः। तत्र किमस्ति, तत्र किञ्चित् विवरणमस्ति। इदानीं भवत् शब्दः अस्ति, भवत् शब्दात् भवतः अयम् इत्यर्थे भवतः अयम् इति विग्रहवाक्यं। भवतः अयम् इति विग्रहवाक्यं। भवतः अयम् इति विग्रहे भवत् शब्दात् ठप् प्रत्ययः भवति। ठप् प्रत्ययः भवति। तत्र वस्तुतः भवत् शब्दात् ठप् प्रत्यये भवति चेत् ठस्य इकः इति इक इति भवितुम् अर्हति। परन्तु अत्र किं भवति, इसुसुक्तान्तात् कः इति सूत्रं वयं पूर्वं पठितवन्तः। इसुसुक्तान्तात् कः इति सूत्रेण तत्र इकं बाधित्वा तत्र कप् प्रत्ययः भवति। कप् प्रत्ययविधायकं सूत्रं वयम् इदानीमेव पठितवन्तः। अस्मिन्नेव प्रकरणे वयं पठितवन्तः इसुसुक्तान्तात् कः इति। तर्हि किं भवति, तत्र भवत् शब्दात् किं भवति, ठक् ककारः इत्यस्ति, ठ, तत्र ठस्य इकः इति सूत्रेण इकि प्राप्ते तं बाधित्वा इसुसुक्तान्तात् कः इति सूत्रेण तत्र कप् प्रत्ययः भवति। क भवति चेत् भवत् क इति रूपं भवति। भवत् क। कित् अस्ति इति कृत्वा किति च इति सूत्रेण आदिवृद्धिः भवति। तर्हि भावत्क इति रूपं भवति। तदेव भावत्कः इति। भवतः अयम् इत्यर्थे भावत्कः इति रूपं भवति। भावत्कः इति एकं रूपं। तदेव तत्र पश्यतु, पुनः अपरमपि अस्ति, अपरं रूपमस्ति भवदीयः इति रूपं। तत् कथं भवति भवदीयः इति, तत्रापि विग्रहवाक्यं तु एवमेव अस्ति। भवत् इति अस्ति, भवतः अयं। भवत् शब्दात् कः प्रत्ययः,
छस् छस् इति प्रत्ययः सकारः इत् भवत् छ भवत् शब्दात् छ प्रत्यय से ई आदेशः भवद् भवत् ईय तत्र किं भवति एक प्रश्नः अस्ति तत्र पश्यतु मनोरमायां भवशब्दात् छस्य ई आदेशे सति भत्वेन भसज्ञा अस्ति पदत्वस्य बाधात् कथं जस्त्वं भवति इति तकारः अस्ति खलु तत्र तस्य तकारस्य तत्र किम् आवश्यकमस्ति तत्र तकारस्य जस्त्वं भूत्वा दकारः भवति तर्हि तत्र दकार विधायकं सूत्रं किमस्ति तत्र इत्युक्ते एकनिमेषः जलां जशोन्ते इति सूत्रेण भवितव्यं जलां जशोन्ते इति सूत्रेण तत्र जस्त्वं भवति परन्तु जलां जशोन्ते इति सूत्रस्य प्रवृत्तिनिमित्तं नाम पदसंज्ञा अस्ति भसज्ञा नास्ति पदसंज्ञा अस्ति परन्तु अत्र तु भत्वेन पदत्वस्य बाधात् भसज्ञया यजिभम् इति अर्थात् यादौ अजादौ अत्र ईय इति अस्ति ईय इति अजादि अस्ति ईय इति अजादि अस्ति चेत् किं भवितुमर्हति पूर्वस्य अङ्गस्य भसज्ञा भवितुमर्हति तेन पदसंज्ञा न भवति इति एकः पक्षः तर्हि कथं जस्त्वं भवितुमर्हति अत्र पदसंज्ञा नास्ति चेत् इति प्रश्नः तर्हि तस्य उत्तरमस्ति एषः प्रत्ययः छस् प्रत्ययः छस् प्रत्यये सकारः इत् अस्ति सकारः इत् अस्ति चेत् सित् भवति चेत् सिति च इति सूत्रेण किं भवति भवशब्दस्य वृद्धत्वमस्ति इति कृत्वा तस्य किं भवति तत्र पदसंज्ञा पदत्वेन भत्वस्य बाधा इति सिति च इति सूत्रेण सूत्रं वयम् इदानीं पठितवन्तः किञ्चित् पूर्वं वयं पठितवन्तः तत्र सिति च इति सूत्रं तु किं विधीयते पदसंज्ञा विधायकं सूत्रं यस्य सकारः इत् भवति सित् भवति सिति परे पूर्वस्य किं भवति अङ्गस्य प्रातिपदिक पदसंज्ञा भवति इति उक्तम् अङ्गस्य पदसंज्ञा विधायकं सूत्रं तर्हि सिति च इति सूत्रेण किं भवति पदसंज्ञा विधायक सूत्रस्य बाधा भवति यदि बाधा भवति चेत् अत्र पदसंज्ञा भवति चेत् छलां जशोन्ते इति सूत्रेण अत्र जस्त्वं भवति तेन किं भवति भवत् ईय इति तकारस्य स्थाने दकारादेशे भवद् ईय भवदीय इति रूपं भवति तर्हि पुनरेकवारं वदामि मूलतः भवत् शब्दात् छस् प्रत्ययस्य तत्र किं भवति ई आदेशः भवत् ईय तकारस्य छलां जशोन्ते इति सूत्रेण जस्त्वे तकारे भवदीय इति प्रातिपदिकम् तस्मात् सुप्रत्यये ऋत्वे विसर्गे भवदीयः इति रूपं भवति इत्यर्थः तत्र विवरणविषयः नाम स्थिति च इति सूत्रेण इति पदत्वेन भत्वस्य बाधा भवति तेन कारणेन तत्र पदसंज्ञा भवति इति अर्थः तत्र पुनः प्रश्नः भावतः इति कथं रूपं भवति इति यदा यदा भवत् शब्दात् भावतः इत्यपि एकं रूपमस्ति तस्य रूपस्य विवरणम् अहं पूर्वम् उक्तवान् इदानीं त्यदादिगणे पठितः भवत् शब्दः भिन्नः
शत्रुप्रत्ययान्तः भवच्छब्दः भिन्नः। शत्रुप्रत्ययान्त भवच्छब्दात् अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् भवत् अण् आदिवृद्धि भावत् अण् भावत सुप्रत्यय विसर्गे भावतः इति रूपं भवति। इत्युक्ते मया पूर्वं प्रतिपादितं भवत् शब्दः द्विधा। एकं तु डवतु प्रत्ययान्तः भवत् शब्दः, सः त्यदादिगणे पठितः शब्दः, तस्माद् ठक् छस् प्रत्ययो स्तः। यः भवत् शब्दः शत्रुप्रत्ययान्तः भवति, तस्मात् शत्रुप्रत्ययान्तात् भवत् शब्दात् भवति अण् प्रत्ययः भवति। अण् प्रत्ययः भवति चेत् भावतः इति रूपं भवति। इति रूपद्वयं भवति। इति रूपद्वयं भवति। तत्र तदेव इत्युक्तं पश्यतु, वृद्धाद् इत्यनुवृत्तेः शत्रन्ताद् अणेव इति तत्र स्पष्टं। किमस्ति? पूर्वसूत्रे भवदष्टक्षसौ इति सूत्रे वयं वृद्धात् इति अनुवृत्तिं कृतवन्तः। तेन रूपपरं नास्ति। भवदिति यत्र यत्र दृश्यते तत्र तत्र ठक्षसौ न भवति। वृद्धसंज्ञकात् भवत् शब्दादेव ठक्षस् भवति, अन्यस्मात् न भवति इत्यर्थः। अग्रिमं सूत्रं काश्यादिभ्यष्टञ्ञिठौ इति सूत्रम्। काश्यादिभ्यष्टञ्ञिठौ इति। तर्हि भवदीयः इति उदाहरणं समाप्तं, भावत्कः इति उदाहरणं समाप्तं, भावतः इत्यपि उदाहरणमस्ति। यदा लेखनकाल भावतः इत्यपि लेखितुं शक्नोति। भावतः, भावत्कः, भवदीयः इति त्रिधा तत्र रूपाणि सन्ति। काश्यादिभ्यष्टञ्ञिठौ इति। काश्यादिभ्यः ठञ् ञिट् इति प्रत्ययद्वयं विधीयते। अत्र काश्यादिगणः ठञ्ञिठौ इति प्रत्ययद्वयं पदद्वयं द्विपदात्मकं सूत्रं, द्विपदं सूत्रं। काश्यादिभ्यः ठञ्ञिठौ, ठञ् ञिट् इति प्रत्ययद्वयं। वृद्धादिति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अधिकारः। काश्यादिगणः अस्ति। काश्यादिगणे तत्र भिन्न भिन्न शब्दाः भवन्ति। काशी, चेदी, सायान्दी, संवाह, अच्युत, मोदमा इति भिन्न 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 शब्दाः भवन्ति। तत्र किञ्चित् सिन्धुमित्र, दासमित्र, सुधामित्र, छागमित्र, साधमित्र, संगमित्र इत्यादि भिन्न भिन्न शब्दाः सन्ति। तत्र दीर्घः गणः तस्मिन् गणे इति काश्यादिगणः। काश्यादिगणपठितशब्देभ्यः वृद्धसंज्ञकेभ्यः काश्यादिगणपठितशब्दाः ठञ् ञिठ इति प्रत्ययो स्तः। ञिठ प्रत्यये ञि इति समुदायस्य आदिर्ञिटुटवः इति इत्संज्ञायां प्रयोगाभावात् ञकार एव इत् तस्य ञित् स्वरः प्रयोजनम् इति अस्ति। ञिठ इति अस्ति। ञिठ ञिठ। तर्हि तत्र किमस्ति?
तत्र ञिठ इत्यत्र आदिर्ञिटुडवः इति एकं सूत्रम्, इत्संज्ञा विधायकं सूत्रम्। यदा प्रत्ययस्य आदौ यः ञि भवति, अनन्तरं टु भवति, डु भवति, एतेषां किं भवति, इत्संज्ञा लोपः भवति। तदेव तत्र आदिः ञिटुडवः इति सूत्रम्। तर्हि तत्र इत्संज्ञा भवति प्रयोगाभावात्। परन्तु किमर्थं यकारः दत्तः अस्ति इति चेत् तस्य ञित् स्वरः प्रयोजनम्, स्वरप्रयोजनार्थं तद् दत्तमस्ति। तर्हि पुनः प्रश्नः अस्ति, तर्हि ञकारः इत् भवति चेत् इठ इति भवति। तत्र इठ इति भवति चेत् ठस्य इकः इति इकादेशः न भवति, केवलं ठ अस्ति चेदेव इक आदेशः भवति, अन्यथा न भवति। तथा तस्य उत्तरमुच्यते। तत्र किमस्ति पश्यतु, ठञः तत्र पश्यतु, ननु एवं सति इठ प्रत्यये ठस्य इकादेशो न स्यात्। तस्य उत्तरम् अंगात् परत्वाभावात् इत्यतः तदुक्तं, कारणम् अंगात् परम् इठ इति आगतं, ठ इति न दृश्यते, इठ इति दृश्यते। तर्हि तस्य उत्तरम् उक्तम्, इकारस्यापि तत्र लोपः भवति, इकारः उच्चारणार्थः इति। तदेव तत्र सूत्रे उक्तं। पश्यतु, इकारः उच्चारणार्थः। कुत्रत्य इकारः उच्चारणार्थः? ञिठ इति प्रत्ययस्य, ञिठ इति प्रत्ययस्य इकारः, ञकारस्य इत्संज्ञालोपः, इकारः तत्र उच्चारणार्थः। तर्हि तदपि गच्छति, केवलं ठ इति अवशिष्यते। तर्हि उभयत्रापि ठ इत्येव अवशिष्यते। ठञ् प्रत्ययेपि ठ इति अवशिष्यते, ञिठ प्रत्ययेपि ठ इति अवशिष्यते। स्वरार्थम् एतद् उभयत्रापि दत्तमस्ति। अनन्तरं पुनः अग्रे पश्यामः। प्रथमम् उदाहरणमस्ति काशिकी इति। काशिकी इति उदाहरणं, काशिकी इति उदाहरणं, ठञ् प्रत्ययस्य उदाहरणं काशिकी। विग्रहवाक्यमस्ति काश्यां भवः, काश्यां भवः इत्यर्थे काशिकी इति रूपं भवति। काश्यां भवः इत्यर्थे काश्याः इयम् इत्यर्थेपि भवितुमर्हति, काश्यां भवः इत्यपि भवितुम्, काश्याः इयम् इत्यर्थेपि वा भवतु। काशी शब्दः, काशी शब्दात् ठञ् प्रत्ययः, काशी ठ, काशी ठ, ठस्य इक, इकादेशः। तर्हि काशी इक। इक, काशी इक, इकारलोपः, इकारलोपः, इकारलोपे सति तत्र पुनः ङीप् प्रत्ययः, ङीप् प्रत्ययः भूत्वा किं भवति, तत्र काशिकी इति रूपं भवति, काशिकी इति रूपं भवति। तत्र ठञ् इति विधिः अस्ति, ठञ् इति विधिः अस्ति इति तिष्ठाणञ् इति तत्र
अन्य अस्ति खलु अन्ते तत्र तत्र ठञ् इति अस्ति खलु तेन तत्र तत्र किं भवति ठ अस्ति तत्र टिट्ठाणञ् इति ठ अस्ति तत्र पुनः तस्य अन्य अस्ति तेन तत्र ङीप् भवति काशिकी इति रूपं भवति तत्र अपरत्रापि समानमेव अस्ति तत्र ङीप् न भवति तत्र तु टाप् भवति तत्र ञिट्ठ अस्ति खलु ञिठ अस्ति तर्हि ठ अस्ति तेन कारणेन तत्र किं भवति तत्र टाप् भवति काशिका इति भवति काशिका इति भवति इति रूपं भवति अर्थात् तत्र रूपद्वयं काशिकी इत्यपि रूपं भवति काशिका इत्यपि रूपं भवति काशिका इति प्रसिद्धा अस्ति तदस्माकं व्याकरणशास्त्रे अपि काशिका ग्रन्थः भवति अष्टाध्यायी क्रमेण तत्र सूत्राणां विवरणं क्रियते इति काशिका इति तदपि काश्याम् अभवत् इति काशिका इत्युच्यते तस्यापि नाम केवलं तत्र काश्याम् एतस्य रचना जाता इति काश्याम् उद्भूतः ग्रन्थः इति तत्र काशिका इति तस्य प्रयोगः तर्हि एवं तत्र काशिका तस्मिन् गणे अपरः शब्दः अस्ति तत्र वेदिका इति शब्दः वेदौ भवा इत्यर्थे वेदी इति यागवेदी इत्यादिकं भवति यज्ञस्य वेदिका तत्र वेदौ भवा इत्यर्थे एवमेवं वेदिशब्दात् ठक् भवति ठञ् भवति चेत् वैदिकी इति